સાથે મળીને નિહાળીએ. પુષ્ટિ મુરલી દ્વારા રજૂ કરતું વલ્ભાષ્ટકમ. ભરતનાટ્યમની અંદર વલ્ભાષ્ટકમનો બધો જ ભાવ આ ભેસાણીય મુરલી આપણી સમક્ષ રજૂ કરે છે. વલ્ભાષ્ટકમ. लीलामृत जलधिभरा क्रांत सर्वोऽपि शश्वत् तस्यैवात्मानुभाव प्रकटन हृदय स्याद्मया प्रादुरासीत् भूमो यः सन्मनुष्याकृतिरति करुणस्तं प्रपद्ये हुताशम् नाविर्भूयाद्भवाश्चेदधिधरणितलं भूतनाथोदितासन् मार्गध्वान्तान्ततुल्या निगमपथगतौ देवसर्गेऽपि जाताः घोषाधीशं तदेन कथमपि मनुजाः प्राप्नुयुर्नैव दैवीम् सृष्टिर्व्यर्था च भूयान्निजफलरहिता देव वैश्वानरैषा नयन्यो वागधीशा श्रुतिगणवचसां भावमाज्ञातुमीष्टे यस्मात् साध्वी स्वभावं प्रकटयति वधूरक्रतः पत्युरेव तस्मात् श्रीवल्लभाख्यत्वदुदितवचनादन्यथा रूपयन्ति भ्रान्ता ये ते निसर्गत्रिदशरिपुतया केवलान्धन्तमूगाः प्रादुर्भूतेन भूमो व्रजपतिचरणाम्भोजसेवाख्यवल्पम् प्राकट्यं यत्कृतं ते तदुत निजकृते श्रीहुताशेति मन्ये यस्मादस्मिन् स्थितो यः किमपि कथमपि क्वापि पाहर्तुमिच्छति यद्धा तद्गोपिकेशः स्ववदनकमले चारुहासे करोति उष्णत्वैकस्वभावोऽप्यतिशिशिरवचः कुञ्जपीयूषवृष्टि दातेष्वत्युग्रमोहासुरनुषुयुगपत्तापमप्यत्र कुर्वन् स्वस्मिन् कृष्णास्यतां त्वं प्रकटयसि च नु भूतदेवत्वमेतत् यस्मादानन्ददं श्रीव्रजजननिचये नाशकं चासुराग्नेः आम्नायोक्तं यदम्भो भवनमनलतस्तच्च सत्यं विभूयत् सर्गादौ भूतरूपादभवदनलतः पुष्करं भूतरूपम् आनन्दैकस्वरूपात्वदधिभूयद्भुत्कृष्णसेवारसाभिः चानन्दैकस्वरूपस्तदखिलमुचितं हेतुसाम्यं हि कार्ये स्वामिन् श्रीवल्लभाग्ने क्षणमपि भवतः सन्निधाने कृपातः प्राणप्रेष्ठव्रजाधीश्वर वदन दिद्युक्
शमनपटुता ख्यापनाय त्रिलोक्याम् अग्नित्वं वणितं ते कविभिरपि सदा वस्तुतः कृष्ण एव प्रादुर्भूतो भवानित्यनुभवनिगमाद्युक्तमानैरवेत्य त्वां श्रीवल्लभे मे निखिलबुधजना गोकुलेशं भजन्ते गोकुलेशं भजन्ते गोकुलेशं भजन्ते इति श्री सुंदर वल्लभाष्टकम्